नमः। सुमकस्येकदन्तस्य कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्ननाशगणाधिपः धूम्रकेतुर्गणाध्यक्ष बालचन्द्रगजाननः द्वादशैतानि नामानि यःपठेत् विद्यारम्भविवाहे च प्रवेशनिर्गमे ततः सङ्ग्रामे सङ्कटश्चैव विघ्नश्चेन जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभीष्टसिद्ध्यर्थं पूजिताः सुरासुरे सर्वविघ्नहर तस्मै श्रीगणाधिपतये नमः। वक्रतुण्ड महाकाय सुरकोटिः समप्रभा निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा सर्वकारेषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरे तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदयङ्कृतरामे लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दिवरश्यामहृदयस्थो जनार्दनः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणमादौ सर्वकार्यार्थसिद्धे। यत्र योगीश्वरो कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयरभूतिर्ध्रुवानीतिर्वधर्मः सर्वेशारम्भकारे सूत्रे श्रीभुवनेश्वरः देवादिशन्तना सिद्धिं ब्रह्मेजा ओमापोहिष्टामयोर्भुव स्नानावर्जे ददातन महेरणाय चक्षुषे यो वः शुभतमो माप्याय समेतु ते विश्वतः सोमवृष्टियं भववाजस्य संघते ॐ तत्संयोरारिणीमः गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तुरः स्वस्तिर्मानुष्यभ्यः ऊर्ध्वं जिगातु वेशजम् शं नोऽस्तु द्विपदेशं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा नारायण पुरुषोऽनुष्टुभ अन्त्यया त्रिष्टुभ पुरुषसूक्तेन अभिषेके विनियोगः भीष्मरस्वस्वादिनः सुरभिनो मुखाकरस्पना आयुग्नस्थापितः स्थापित श्रीलक्ष्मी सहित सत्यनारायण देवताभ्यं नमः। रतिस्थानं समर्पयामि। ॐ कृतं मिमीक्षे कृतमस्य योनिर्कृते वीतो कृतमवश्य धाम अनुस्वधर्मावह मादयस्व स्वाहा कृतं वृषभवक्षे हव्यं स्थापित लक्ष्मी सहित सत्यनारायण देवताभ्यं नमः। घृतस्नानमर्पयामि। घृतस्नानानं द्रव्येण मधुस्नानं च करिष्ये। वातारुतायते मधुक्षरन्ते सिन्धवः माध्वेन वः सन्तोषते मधुनक्तमतोषसुरमधुमत्पात्येवं व्रजः मधुरौरस्तु नः पिता मधुमान् वनस्पतिर्मधुमानमस्तु सूर्यः मार्गर्गावो भवन्तु नः। स्थापित श्रीलक्ष्मी सहित सत्यनारायण देवताभ्यं नमः। मधुस्नानं समर्पयामि। ॐ स्वादुरूपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहृदुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमान् अदाभ्यः। श्रीलक्ष्मी सहित सत्यनारायण देवताभ्यं नमः। शर्करस्नानं समर्पयामि। श्रीलक्ष्मी सहित सत्यनारायण देवताभ्यं नमः। परिमलद्रव्यस्नानं समर्पयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपामुञ्जे करिष्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके
కొంచెం కుంకుమ सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते स्थापित लक्ष्मी सहित सत्यनारायण देवताभ्यं नमः हरिद्रास्नानं समर्पयामि रञ्जितस्नानम् ओं गौरीर्मिमाया सलिलानि कक्षप्ते कपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूषि सहस्राक्षरब्रह्मम् स्थापित देवताभ्यं नमः रञ्जितस्नानं समर्पयामि मोदकस्नानम् ॐ कलशस्य मुखे विष्णु कण्ठे रुद्रसमाश्रितः मूले युतो मध्ये मातृणाश्रितः कुक्षौ दुसागर सप्तद्वैभवसुन्दरः ऋग्वेदो वैदर्वेद सामवेद अथर्ववर्णः अङ्गैषेदा अकलशाम्बायाश्रितः अत्र गायत्रे सावित्रे शान्तिकरिपुष्पदा आजान्तदेवपूजार्थं दुर्गच्छेदारदाः स्थापित श्रीलक्ष्मी सहित सत्यनारायण देवता